ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। मंत्रम् उच्चारयामः। पराञ्चिखानि व्यतृणत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन्। कश्चिद्धीरः प्रत्यगात्मानमैक्षत् आवृत्तचक्षुरमृतत्वमिच्छन् पराचः कामाननुयन्ति बालाः ते मृत्योर्यन्ति विततस्य पाशम्। अथ धीरा अमृतत्वं विदित्वा ध्रुवमध्रुवेष्विह न प्रार्थयन्ते
एवं पूर्वमन्त्रेषु अस्माभिः दृष्टम् अयम् आत्मतत्त्वम् इदं यदात्मतत्त्वं किमर्थम् अस्माभिः न ज्ञायते यद्यपि अहमिति बोधः अस्ति परन्तु अहम् इत्यत्र बोधे एतस्मिन् देहादिकं सर्वं स्वीकृत्य बोधः अस्ति। देहादिकं त्यक्त्वा परित्यज्य वास्तविकः बोधः एषः नास्ति। नास्ति इति न तावदेव परन्तु तद् विषये भ्रमाः अपि सन्ति। विचारेण कदाचित् बोधः नास्ति परन्तु किञ्चित् विचारेण अवगम्यते परन्तु अत्र तथापि स्थितिः नास्ति। बहुविचारं कृत्वा अपि न तथा अवगम्यते यतोहि सामान्यविचारेण अथवा बहुविचारेण बहुविचारं सामान्यविचारम् इति अत्र भेदः इत्युक्ते सामान्यतया सर्वेपि जन्तवः विचारं कुर्वन्ति। सर्वे प्राणिनः विशेषविचारं ये कुर्वन्ति ते किञ्चित् विशेषज्ञाः भवन्ति। तत्तद् विषयेषु तज्ञाः अर्थात् वैज्ञानिकाः वा इति वयं वक्तुं शक्नुमः। वैज्ञानिकानाम् अपि दृष्टिपथं प्रति इदमात्मतत्त्वं न तथा स्वाभाविकतया प्राप्यते अवलोक्यते दृश्यते इति भावः। किमर्थम् एवं यतोहि तेषामपि दृष्टिः अधिकाधिकं कुत्र अस्ति जगति बहिः एव बहिरेव जगतः पदार्थेषु एव तत्रैव किमपि किमपि अन्वेषणं प्रचलति। निश्चयेन नूतनं किमपि अन्विष्य आनयन्ति संदेहः नास्ति परन्तु तस्यापि किमपि मूलम् इति कदाचित् केचन अवगच्छन्ति। तेषु वैज्ञानिकेषु अपि बहवः अवगन्तुं न शक्नुवन्ति अतः ते किमपि पृथक् नाम्ना चिन्तयन्ति। काचित् शक्तिः इति किमपि चिन्तयन्ति परन्तु तदेव आत्मतत्त्वम् इति चिन्तनं तेषामपि न भवति। अतः एतत् अधिकृत्य एव श्रुतिः वदति पराञ्चिखानि व्यतृणत् स्वयंभूः। एतस्मात् कारणात् पराम् एव पश्यति न अंतरात्मानं पश्यति इत्यर्थः। परन्तु कश्चन आवृत्तचक्षुः यः प्रत्यगात्मानम् इच्छति प्रत्यगात्मानम् अवगन्तुं ज्ञातुम् इच्छति अस्मादृशः कश्चन सः एतस्मिन् जगति तदर्थं प्रयासं करोति तिष्ठति बाह्यविषयाणां यत्किमपि चाकचक्यमस्ति तत्र आकर्षितः न भवति तत्सर्वं त्यक्त्वा स्थिरतया विचारं करोति चेत् सः एव कश्चित् धीरः इति उच्यते। अयं धीरः एषः एव अमृतत्वं विजानाति।
अध्रुवेषु इह अर्थात एतस्मिन् अनित्ये संसारे अनित्यान् पदार्थान् सः न कांक्षते न इच्छति। एतस्मात् विपरीतं सर्वे मूढाः सन्ति इति उक्तम्। एतावत् श्रुत्वा अस्माकं मनसि तस्य आत्मतत्त्वस्य विषये एतस्य विषये बुभुक्षा वर्धते, प्राप्तुम् आकांक्षा वर्धते। वयं तदर्थम् इदानीं विशेष प्रयासं कर्तुम् उद्युक्ताः भवामः। एवं चेत् एतदात्मतत्त्वं विदित्वा ये विवेकिनः सन्ति ते विवेकिनः विद्वांसः अन्ततो गत्वा ब्रह्माण्डस्य कमपि विषयं न इच्छन्ति। स्वर्गः स्वर्गादिविषयः अथवा ये एवं चिन्तयन्ति अत्रैव स्वर्गः अस्ति, एवं चेत् अत्र यः स्वर्गः इति तेषां धिया वर्तते, तेषां बुद्ध्या एवं चिन्तनमस्ति अथवा बुद्धौ एवं विषयः अस्ति, ते अपि अनित्यत्वात् एतं विषयं नेच्छन्ति। एवं चेत् 50% समस्या गता। इदानीं 50% किमस्ति? आत्मतत्त्वस्य अवबोधनम् इति। अतः एतस्य आत्मतत्त्वस्य अवबोधनं ज्ञानं केन विधा भवेत्, कथं भवेत् इति अग्रिममन्त्रद्वारा श्रुतिः पुनः दर्शयति। मन्त्रोच्चारणं कुर्मः। अत्र किञ्चित् संगतिः अस्ति। भाष्ये प्रथमं संगतिं पश्यामः। यत् विज्ञानात् न किञ्चित् अन्यत् प्रार्थयन्ते ब्राह्मणाः यज्ञानात् किञ्चित् अन्यत् प्रार्थयन्ते ब्राह्मणाः कथं तदधिगमः इति उच्यते। कथं तदधिगमः इति उच्यते। यत् विज्ञानात्, यत् विज्ञानात् इत्युक्ते यदात्मतत्त्वं यत् ब्रह्मतत्त्वं तस्य विज्ञानं यदि भवति तर्हि तस्मात् किं फलं? यत् विज्ञानात् न किंचित् अन्यत् प्रार्थयन्ते। एकवारम् आत्मनः पूर्णरूपस्य बोधः अभवत्। अहमेव सच्चिदानन्दः, सच्चिदानन्दस्वरूपः, अहं पूर्णः, अहं नित्यः, मरणादिभयं नास्ति, अहम् अजः, विकाराः न सन्ति। यः जायते तस्य मरणं, यः जायते तिष्ठति तस्य वृद्धावस्था, तस्य सुखम दुखम इत्यादि भिन्न भिन्न रूप प्रकारकाणाम् अनुभवः। परन्तु आत्मस्वरूपस्य यदा बोधः भवति तदा तत्र यदि अहं पूर्णः अस्मि तर्हि अहं किं प्राप्तुम् इच्छामि? न कापि इच्छा मम तिष्ठति तदानीं तत्र। अतः आत्मतत्त्वस्य विज्ञानेन, तस्मात् विज्ञानात् न किंचित् अन्यत् प्रार्थयन्ते। के ते? ब्राह्मणाः। ब्राह्मणाः इत्युक्ते ब्रह्मज्ञानिनः। ब्रह्मज्ञानिनः इत्युक्ते ब्रह्म एव चैतन्यं, चैतन्यमेव आत्मा, चेतनः एव आत्मा इति। अतः ये ब्राह्मणाः सन्ति ते न किमपि अन्यत् इच्छन्ति इति। एवं चेत् मया अपि तथा भाव्यम् इत्युक्ते मया अपि तथा ब्राह्मणेन भाव्यम्।
यदि मयापि तथा ब्राह्मणेन भाव्यं तर्हि कथं तस्य आत्मतत्त्वस्य ब्रह्मतत्त्वस्य अधिगमः अधिगमः इत्युक्ते प्राप्तिः भवेत् इति उच्यते इति उच्यते इत्युक्ते इति वारं वारम् उक्तमस्ति। तदेव भिन्न भिन्न शब्दैः तस्य बोधनाय प्रयासः क्रियते। यतो हि यावता बुद्धौ मनसि स्पष्टता न भवति 100% तस्य बोधः न भवति तावता तदर्थं वारं वारं श्रोतव्यं भवति। प्रश्नानां जिज्ञासानां समाधानम् अपि प्राप्तव्यं भवति। आचार्याः तदेव कुर्वन्ति, श्रुतिः तदेव कुर्वती अस्ति यमराजमुखेन। अतः तद् उच्यते मंत्रः येन रूपं रसं गन्धं शब्दान् स्पर्शांश्च मैथुनान् एतेनैव विजानाति किमत्र परिशिष्यते एतद्वै तत् गन्धं शब्दान् स्पर्शांश्च मैथुनान् एतेनैव विजानाति किमत्र परिशिष्यते प्रायः सर्वेपि शब्दाः सर्वाणि पदानि पृथक् सन्ति तथापि एकवारं पदच्छेदः येन रूपं रसं गन्धं शब्दान् स्पर्शान् च मैथुनान् एतेन एव विजानाति किम अत्र परिशिष्यते एतत् वा अथवा वै तत् एतत् वै तत्। येन रूपं रसं गन्धं द्वितीयान्तमस्ति विजानाति येन विजानाति किं विजानाति रूपं विजानाति रसं विजानाति गन्धं विजानाति। अतः अन्वयापि तथैव साक्षात् अस्ति येन अन्वयं पश्यामः येन रूपं रसं गन्धं शब्दान् स्पर्शान् मैथुनान् च विजानाति एते च एतेन एव विजानाति। अथवा विजानाति इति क्रियापदस्य द्वितीयवारम् अध्याहारं कृत्वा अपि अन्वयः भविष्यति येन रूपं रसं गन्धं शब्दान् स्पर्शान् मैथुनान् च विजानाति इति। पुनः एतेन एव विजानाति अत्र किं परिशिष्यते एतत् वै तत् इति अन्वयक्रमः। प्रतिपदम् एकवारम् अर्थं पश्यामः। पदार्थः सरलः एव अस्ति येन येन इत्युक्ते ज्ञानात्मना अयम् आत्मा अत्र द्विधा परिकल्प्यते देहादिकम् अधिकृत्य अज्ञानी आत्मा देहादि व्यतिरेकेण
अयम ज्ञानी आत्मा अतः विजानाति इति व्यवहारः अस्ति तस्मात् इदानीम् अज्ञानात्मना न परन्तु ज्ञानात्मना इत्यर्थः अतः येन ज्ञानात्मना तृतीयान्तमस्ति रूपम रूपम अर्थात चक्षुरिन्द्रियस्य विषयः अस्ति रूपम श्रोत्रेन्द्रियस्य विषयः शब्दः अतः एतानि यानि ज्ञानेन्द्रियाणि सन्ति तेषां ये विषयाः सन्ति तेषां विषयाणां बोधः भवति तदर्थमत्र कानिचन पदानि दृष्टान्तत्वेन दर्शयति रूपम अर्थात चक्षुरिन्द्रिय विषयम् रसम अर्थात रसः रसनेन्द्रिय विषयः रसनेन्द्रिय विषयम् रसम् इति द्वितीयान्तम् अतः पदार्थे अपि द्वितीयान्तं भविष्यति अन्यथा रसः इत्युक्ते रसनेन्द्रिय विषयः गन्धं घ्राणेन्द्रिय विषयम् शब्दः अस्ति शब्दानपि जानाति अतः शब्दः श्रोत्रेन्द्रिय विषयम् शब्दान् श्रोत्रेन्द्रिय विषयान् इत्यर्थः स्पर्शान् त्वगिन्द्रिय विषयान् इत्यर्थः विजानाति विशेषेण जानाति इति विजानाति अर्थात सम्यक् जानाति विशेषेण इत्युक्ते विशिष्ट रूपेण तस्य सभेदं पूर्णतः जानाति इत्युक्ते सम्यक् जानाति एतेन एव एतेन इत्युक्ते एतेन विज्ञानात्मना एव येन रूपं रसम् इति उक्तं तेन एतेन अतः एतेन एव अर्थात विज्ञानात्मना एव विजानाति विजानाति अर्थात सम्यक्तया जानाति इत्यर्थः किमत्र परिशिष्यते अतः किम अत्र अत्र इत्युक्ते इह लोके किम इति कैमुक्तिकमस्ति अर्थात लोके एते पंच विषयाः एव सन्ति केवलं पंच विषयाः एव लोके इत्युक्ते रूपात्मकाः विषयाः शब्दात्मकाः विषयाः स्पर्शात्मकाः विषयाः रसात्मकाः विषयाः गंधात्मकाः विषयाः अतः गंधात्मकाः रसात्मकाः रूपात्मकाः इति कथनेन एतान् पंच अंशान् विहाय षष्ठः अंशः कोऽपि नास्ति एव यतो हि सृष्टिः एतैः पंचतत्त्वैः एव अस्ति षष्ठं न किमपि तादृशं तत्त्वं येन प्रकृतिरुत्पद्यते सृष्टिरुत्पद्यते इत्यर्थः अतः एते एव विषयाः सन्ति पंच विषयाः एतेषां पंच विषयाणाम् अर्थात सर्वेषां विषयाणाम् अर्थात ब्रह्मांडे विद्यमानानां सर्वेषां विषयाणाम् बोधः एतेन ज्ञानात्मना एव भवति इदानीम् अवबोद्धुं षष्ठः कः विषयः कोऽपि विषयः नास्ति अतः अत्र किम् अधिकम् अवबोद्धुं न किमपि तदर्थमुच्यते नान्यत् किंचन इह लोके न अन्यत् किंचन किमपि परिशिष्यते परिशिष्यते इत्युक्ते अवशिष्यते अवशिष्यते अर्थात ज्ञातव्यत्वेन किमपि न वर्तते इत्यर्थः आत्मना अन्यत् किमपि ज्ञेयम् अत्र नास्ति इति विषयान् अधिकृत्य विषय दृष्ट्या विषय दृष्ट्या
अन्यथा यदा विचारः क्रियते तदा आत्मानं विहाय एते ये विषयाः पदार्थाः सन्ति ते अपि न किमपि एतस्मिन् आत्मनि एव विवर्तरूपेण भासन्ते, एतद् रूपेण भासन्ते। अतः आत्मा एव सम्पूर्णस्य जगतः अभिन्न निमित्त उपादान कारणमस्ति। इत्युक्ते अभिन्नम् उपादानं नाम उपादानत्वेन पदार्थत्वेन यत्किमपि दृश्यते न तथा किमपि यदस्ति तद् आत्मनः एव रूपं तद् आत्मा एव इति अभिप्रायः। तद्वत् तद्रूपेण भासते इति सः अपरः विचारः। परन्तु अत्र ज्ञानस्य एषा एका प्रक्रिया सर्वान् विषयान् अधिकृत्य तेषां विषयाणाम् एषः यः बोधः भवति सः बोधः केन प्रकारेण भवति, कस्य उपस्थित्यां भवति इति अत्र दर्शयति। एकः प्रकारः अस्ति। एतत् वै तत्, एतत् एतदर्थात् एतद् यत् इदानीं मया निरूपितम् उत निरूप्यते, एतद् वै वास्तविकतया वस्तुतः तत्, तत् इत्युक्ते यत् त्वया पृष्टमासीत्। हे नचिकेतः त्वया यत् पृष्टमासीत् तदेतदेव। अस्तु, सामान्यः अर्थः इत्युक्ते येन विज्ञान स्वरूपेण आत्मना एते सर्वे विषयाः अवबुध्यन्ते, एतेषां विषयाणां सर्वेषां विषयाणां ज्ञानं भवति। सर्वेषां विषयाणां ज्ञानं भवति इत्युक्ते एतेनैव आत्मना भवति। तर्हि किम् अन्यः अपि किमपि तादृशमस्ति, तादृशः अस्ति ज्ञानस्य कृते तस्यापि उपयोगिता सहायं वा तेन वा भवति इति। यतोहि यथा उच्यते रूपादीनां ज्ञानं चक्षुरिन्द्रियेण भवति इति एकम्, शब्दादि विषयाणां ज्ञानं श्रोत्रेन्द्रियेण भवति इति द्वितीयम्। तथैव त्वगिन्द्रिय विषयाः ये स्पर्शाः सन्ति, शीतस्पर्शाः उष्णस्पर्शाः कर्कशस्पर्शाः कोमलस्पर्शाः एतेषां स्पर्शादि विषयाणां ज्ञानं त्वगिन्द्रियेण भवति। तथैव आम्लं वा कटु वा लवणं वा कषायं वा इत्यादि रसानां विषयः रसनेन्द्रियद्वारा भवति। तथैव गन्ध गन्धः इति भिन्न भिन्न गन्धाः ये सन्ति तेषां ज्ञानं घ्राणेन्द्रियद्वारा भवति। अतः इतोपि ज्ञानस्य कृते किमपि अस्ति वा इति न अन्यत् किमपि वर्तते इति वक्तुमत्र किमुच्यते, एतेन एव विजानाति। अत्र मैथुनाञ्च इति शब्दस्य व्याख्यानं कृता। तत्र मैथुनान्, मैथुनान् अर्थात् जननेन्द्रिय विषयाः इत्यर्थः। जननेन्द्रिय विषयाणामपि सुखम् अनुभवः यः अस्ति तदपि सर्वमपि एतेन विज्ञान स्वरूपेण आत्मना एव ज्ञायते इति विजानाति। इत्युक्ते इतोपि अन्यत् किमपि घटकं यथा चक्षुः श्रोत्रं रसना इत्यादि एतानि इन्द्रियाणि सन्ति परस्परम् एकैकं विषयं ज्ञापयितुं, तथैव अन्यत् किमपि घटकमस्ति वा नास्ति। यत् किमपि अस्ति तत्सर्वमपि एतेन एव विजानाति, एतेन आत्मना एव जानाति। एवं चेत् अत्र पुनः अवगन्तुं किमपि अवशिष्यते, अत्र न किमपि परिशिष्यते। अतः मूलं गृह्णातु। सर्वेषां विषयाणां पदार्थानां बोधः येन भवति तदेव भवतः प्रश्नस्य उत्तरमस्ति इति एतद्वै तत् सामान्यः अर्थः। विशेषं भाष्येन वयं पश्यामः। भाष्यम् एकवारं पश्यन्तु।
येन विज्ञानस्वभावेन आत्मना येन विज्ञानस्वभावेन आत्मना रूपं रसं गन्धं शब्दान् स्पर्शांश्च रूपं रूपं रसं गन्धं शब्दांश्च मैथुनान् मिथुननिमित्तान् मैथुनान् निमित्तान् सुखप्रत्ययान् विजानाति विस्मृतं जानाति सुखप्रत्ययान् विजानाति इष्टं जानाति सर्वो लोकः सर्वो लोकः यत् विज्ञानः येन विज्ञानस्वभावेन येन इत्यस्य अर्थः येन इति मन्त्रस्य शब्दः अस्ति येन येन अर्थात् येन विज्ञानस्वभावेन किमस्ति सर्वनां शब्दानां प्रयोगः संज्ञा शब्दस्य अनन्तरम् एव भवति। उदाहरणं यथा बालकः गच्छन् अस्ति, अतः सः मम बालकः, मम पुत्रः, मम शिष्यः। बालकः इति तेन सह, अथवा राजेशः गच्छन् अस्ति, अतः सः राजेशः इति कथनानन्तरं सः इति सर्वनामपदस्य प्रयोगः। इत्युक्ते अनुक्षणं राजेशः गच्छन् अस्ति, तत्र रामरावणयोः युद्धं प्रवृत्तमासीत्, अत्र अयं राघवेन्द्रः पाठयन् अस्ति इति विविध संज्ञापदानाम् उपयोगानन्तरं राजेशः गच्छन् अस्ति इति प्रथमस्य वाक्यस्य कृते सः एतस्य पुत्रः इति वक्तुं न शक्यते। तदानीं सः यद् उक्तं भवति तत् अतिसमीपम् उक्तं यत् वाक्यं तस्मिन् वाक्ये संज्ञा यदर्थम् उपयुक्ता अस्ति तस्य कृते एव सर्वनामपदस्य उपयोगः भवति। अतः अत्र येन रूपं रसम् इति यदा उक्तं येन, तर्हि येन इति सर्वनामपदमस्ति। यत् इति पदस्य तृतीयान्तं पुल्लिङ्गे येन, अतः येन इत्युक्ते निकटं समीपे इत्युक्ते पूर्वमन्त्रे यस्य आत्मनः विषयः प्रचलति सः आत्मा इति अर्थः। अतः अत्र उच्यते येन आत्मना। अयमात्मा किं स्वभावकः? विज्ञानस्वभावकः। अतः येन इत्यस्य अर्थः अभवत् येन विज्ञानेन विज्ञानस्वभावेन आत्मना। विज्ञानस्वभावकः इत्युक्ते आत्मा स्वभावतः विज्ञानरूपः एव अस्ति। स्वभावः इत्युक्ते सामान्यः अर्थः अपि सामान्यमर्थमपि पश्यामश्चेत् स्वभावः इत्युक्ते प्रकृतिः। प्रत्येकस्य जनस्य यथा प्राणिनां स्वभावः भवति, वृश्चिकस्वभावः अस्ति दंशकरणं, साधुस्वभावः अस्ति रक्षणम्। एवं स्वभावः इत्युक्ते प्रकृतिः तस्य इति उच्यते। प्रकृतिः इति यत् स्वभावः इति यत् पदम् एतदत्र उच्यते तत्र देहेन्द्रियादिकं सर्वम् अधिकृत्य उच्यते। अतः देहेन्द्रियादिकम् अधिकृत्य अपि स्वभावः इत्यस्य प्रकृतिरित्यस्य एष अयं यः बोधः अस्ति। देहेन्द्रियादिरहितं यत् आत्मतत्त्वमस्ति तस्य किं रूपम् इति वक्तव्यं चेत् तस्य मूलरूपं यदस्ति तदेव
तस्य प्रकृतिः तस्य स्वभावः इति वक्तव्यं भवति शब्दप्रयोगेन। अन्यथा आत्मनः आत्मनि का प्रकृतिः, आत्मनः तस्य स्वस्य कः स्वभावः तदयमेव अस्ति। एतदेव रूपम्, एतदेव रूपम् इत्युक्ते तस्य कृते पुनः अन्य विशेषणस्य आवश्यकता न भवति। परन्तु अर्थावबोधनाय पदानां प्रयोगः करणीयः भवति। एवं चेत् स्वरूपतः यदा विज्ञानरूपः आत्मा अस्ति तथापि अस्माकं अवबोधनाय विज्ञान स्वभावः इति उच्यते। इत्युक्ते यथा केचन भवन्ति, ते यत्र कुत्रापि यदा गच्छन्ति कमपि जनं कष्टे पतितं यदा पश्यन्ति तदा स्वस्य सर्वाणि कार्याणि त्यक्त्वा अपि तस्य साहाय्यं कुर्वन्ति। एतत् किमस्ति तस्य स्वभावः। स्वयं बुभुक्षितः एव तिष्ठति तथापि अन्येभ्यः भोजनं ददाति। स्वभावः। स्वयं कष्टं प्राप्य अपि अन्येषां कृते सुखाय प्रयतते इति स्वभावः। अतः स्वभावः अपि यथा यादृशः तस्य मनोभावः तदनुसारं तस्य स्वभावः प्रकटितः भवति। अतः कश्चन दुष्ट स्वभावः कस्यचित्, कस्यचित् साधु स्वभावः। अतः स्वभावः एतद्यदुच्यते तत् तस्मिन् विषये तस्य स्वाभाविकतया गतिः अस्ति। अतः आत्मा स्वरूपतः ज्ञान स्वरूपः अस्ति। अतः स्वाभाविकतया ये केपि पदार्थाः सन्ति तान् सर्वान् पदार्थान् आत्मा एव अवबोधयति। यदा विजानाति इति वदामः चेत् सर्वेषां स्वरूपतः बोधः अस्ति। स्वरूपतः बोधः अस्ति तदेव व्यवहारदृष्ट्या जगति देहेन्द्रियादिभिः सह विद्यमानाः वयम् अस्माकं सर्वेषां कृते यदि किंचित् अपि अवबुध्यते तत्र अवबोधः भवति ज्ञायते तर्हि तस्य मूलं कारणं किमस्ति? मम एव स्वभावः इति किमपि अस्ति किमस्ति। अतः पश्यामः बालः अपि अन्येषाम् अस्माकं विषयं त्यजामः। लघुबालः पित्रा सह यदा गच्छति तदा वारं वारं पृच्छति पितः किं तत्, पितः एतत् किं, पितः एतत् किम् इति पृच्छन् भवति। कदाचित् प्रातः काले पृष्टमासीत् एकं काकं दृष्ट्वा किमेतत्, पितः वदति काकः अस्ति। मध्याह्ने पुनः काकं दृष्ट्वा किम् एतत्, काकः अस्ति। सायंकाले पुनः दृष्ट्वा वदति किम् एतत्, काकः। कदाचित् 50 वारमपि वदति, पृच्छति, वदति, सः उत्तरं ददाति। अतः बालकस्यपि स्वभावः कः इत्युक्ते किम् एतत् किम् एतत् किम् एतत्। तथा अस्माकं स्वभावः इदानीं निर्गतः वा नास्ति। यान् वयं न स्मरामः, यान् पदार्थान् न स्मरामः अथवा न जानीमः अथवा प्रथमवारं दृष्टं तत्र किमेतत्। कदाचित् न पृच्छामश्चेदपि मनसि तु प्रश्नः भवति किमेतत्। न पृष्टं भिन्नः विषयः। कीदृशः जनः अस्ति जनं दृष्ट्वा प्रष्टव्यं भवति। यदि कस्यचित् बॉस् अस्ति चेत् तस्य उत्पीठिकायाः उपरि किमपि स्थापितमस्ति, इदानीं डिस्कशन् विषयः तत् वस्तु नास्ति चेत् एतत् किमिति कोऽपि पृच्छति न पृच्छति। परन्तु एतत् किमिति मनसि जिज्ञासा भवति उत न भवति? भवति। अतः प्रतिपदार्थं सामान्यतः बाह्य विषयानपि अवगन्तुं यदा जिज्ञासा भवति
तदा तस्य कः अर्थः अभवत्? तस्य अयं स्वभावः अस्ति। किम् एतत् इति मया ज्ञातव्यम् एव, मया बोद्धव्यम् एव इत्यर्थः। अतः आत्मा स्वयं स्वभावेन विज्ञान स्वभावः अस्ति। विज्ञान स्वभावेन आत्मना सर्वमपि विजानाति। रूपम अर्थात चक्षुरिंद्रिय विषयाः ये सन्ति, यत्किमपि रूपम आकारं तत्सर्वं विजानाति। रसं विजानाति, गंधं विजानाति, शब्दान् सर्वान् शृणोति, विजानाति, स्पर्शांश्च विजानाति। मैथुनान्, मैथुनान् अर्थात इदानीं रूपं रसं गन्धं, रूपः रूपः रसः गन्धः, एते सर्वे अस्माकं कृते सुपरिचिताः शब्दाः सन्ति। अतः एतेषां सर्वेषां शब्दानाम् अत्र व्याख्या अनावश्यकी। तदर्थम् अत्र भाष्यकारेण न किमपि लिखितं, परन्तु मैथुनमिति विषयमधिकृत्य तत्र शब्दार्थः तस्य परिचयः प्रदत्तः। मैथुनान् इत्युक्ते मिथुन निमित्तान्। मिथुनम् अर्थात् परस्पर मेलनेन सुखं प्राप्यते, अतः तत्सर्वं मिथुनमिति उच्यते। अतः तादृशं मिथुनं, मिथुन निमित्तान् सुख प्रत्ययान्, सुख प्रत्ययान्, प्रत्ययः इत्युक्ते बोधः, ज्ञानं। सुखस्य यः बोधः भवति, यत् ज्ञानं भवति, तत् तान् अपि विजानाति। वि उपसर्गपूर्वकं विजानाति, विस्पष्टं जानाति, विशेषेण जानाति। अर्थात तस्य या विशेषता, यः भेदः अन्येभ्यः एतस्मिन् यत् पृथक्त्वं तत्सर्वं वि इत्यस्य अपरार्थः अस्ति स्पष्टतया, विस्पष्टं जानाति इति। कः जानाति? वयं जानीमः। वयम् इत्युक्ते सर्वः लोकः। अहं, भवान्, भवती, ते, एते सर्वेपि ते एव अयं लोकः। सर्वः लोकः विजानाति इत्यर्थः। ननु न एवं प्रसिद्धिः ऋण एवं न एवं प्रसिद्धिः लोकस्य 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 आत्मना देहादिविलक्षणेन अहं विजानामि इति। आत्मना देहादिविलक्षणेन विजानामि इति। देहादिसङ्घातः अहं विजानामि इति तु। प्रजानाति तु सर्वः लोकः अवगच्छति। अत्र सर्वः अपि विस्पष्टं विजानाति इति यदा उक्तं, तदा कश्चन अस्मादृशः किञ्चित् शास्त्रं पठति, अध्ययनं करोति, सः विचारं कृत्वा वदति, एवं तु नास्ति। यथा भवान् वदति, ननु न एवं प्रसिद्धिः, एवं प्रकारेण तु प्रसिद्धिः नास्ति। एवं प्रकारेण प्रसिद्धिः नास्ति इत्युक्ते कथं प्रसिद्धिः? आत्मना देहादिविलक्षणेन अहं विजानामि इति। इत्युक्ते सर्वोऽपि लोकः कथं विजानाति? अहमिति यदा वदति तदा अहं प्रसादः, अहं सरस्वती, एवं यदा उच्यते, एवं वदति। अथवा कदाचित् पदमधिकृत्य अहं वैद्यः, अहं शिक्षकः, शिक्षिका वा, कदाचित् सम्बन्धमधिकृत्य अहं गुरुः, अहं शिष्यः, अहं पिता, अहं पुत्रः, माता, भगिनी, सम्बन्धान् अधिकृत्य एते सर्वे सम्बन्धाः देह सम्बन्धाः सन्ति। देहस्य जन्म आधारेण कुटुम्बं प्रति गच्छति सम्बन्धः। एवं कुटुम्बम् अधिकृत्य कुटुम्बे विद्यमानान् सर्वान् सदस्यान् अधिकृत्य सम्बन्धः अग्रे गच्छति।
पुनः तेषां सर्वेषां तेषां सदस्यानामपि भिन्न भिन्न संबंधान् अधिकृत्य पृथक् पृथक् संबंधान् अधिकृत्य संबंधः पुनः अग्रे गच्छति। एवं लोके वयं पश्यामः। अतः अहम् इति कथनेन तेन सह मम इति ममेदम् इति व्यवहारेण संबंधादिकम् अधिकृत्य पुनः मयि अपि भिन्न भिन्न परिवर्तनानि भवन्ति। मम संबोधने अपि परिवर्तनानि भवन्ति। एवमेव व्यवहारः अस्ति। अतः यदा कश्चन पृच्छति भवान् कः अथवा एषः कः इति एकं बालकम् अधिकृत्य एषः मम भागिनेयः इति तेन उच्यते, भगिन्याः पुत्रः इति। आहत्य सर्वस्यपि लोकस्य एषः अयं व्यवहारः देहादिकम् अधिकृत्य तथैव इन्द्रियादि विषये अपि वयं बहुवारं चर्चितवन्तः। अतः न स्मरामि। न चेत् अहं बुद्धिमान् अस्मि इति, अहं वेदान्ती, अहं भक्तः, अहं व्याख्याता, कविः, एवं बहूनि संबोधनानि एतानि सन्ति। एतान् सर्वान् विषयान् अधिकृत्यपि तस्य सः स्वात्मानं परिचाययति। स्वात्मानं परिचाययति इत्युक्ते देहेन्द्रियादिकम् अधिकृत्य एव, न तु अहम् एतेभ्यः पृथक्। एतेभ्यः पृथक् इति चिन्तयति चेत् सा मातुला भवति वा, पिता भवति वा, माता भवति वा? न भवति। अतः देहादि विलक्षणेन अहं न विजानामि, नाहं विजानामि, अर्थात अहं स्वात्मानं न विजानामि, अहमेवमेव विजानामि खलु। एवमेव सर्वः लोकः इत्युक्ते वयं सर्वेपि तथैव जानीमः, व्यवहारं कुर्मः इति। देहादि संघातः अहं विजानामि इति तु सर्वः लोकः अवगच्छति किम्? देहादि संघातः अहं विजानामि इति तु सर्वः लोकः अवगच्छति? प्रश्नः अस्ति। अर्थात न अवगच्छति इति उत्तरम्। वयं सर्वे एवम् अवगच्छति। वयं तु किञ्चित् वेदान्त श्रवणं कुर्मः, अतः कदाचित् इदानीम् अहं पृच्छामि चेत् भवन्तः वदेयुः। परन्तु वेदांत कक्षां विहाय यदा कोऽपि पृच्छति चेत् किं वदामः, किम् उत्तरमस्ति? ये वेदान्तं न पठन्ति ते वेदान्त वातावरणे यदा न सन्ति। वेदांत वातावरणम् अस्ति चेत् तत्र ते सर्वेषां पुरतः अपि किमपि किमपि वेदान्तं वदन्ति। तत्र न सन्ति चेत् कथं व्यवहारः भवति? अर्थात् अहं देहादि संघातः नास्मि इति न कश्चनपि जानाति, न वदति। यदि जानाति चेत् किमर्थं रोदनं कुर्यात्, किमर्थं धावनं कुर्यात्? धावनं करोति, रोदनं करोति, इच्छाः सन्ति, तत्प्राप्तये प्रयासं करोति, न प्राप्तं चेत् मनसि दुःखं भवति। एवं एतत् सर्वं व्यवहारं यदा पश्यामः तदा वेदान्ती अपि, वेदान्तिनः अपि एतया दृष्ट्या अहं देहादि संघातः नास्मि इति केवलं वदति, न जानाति। अतः प्रश्नः उत्तमः एव अस्ति। एवं चेत् विवेकं कारयति भगवान् भाष्यकारः। न तु एवं देहादि संघातस्यापि शब्दादि स्वरूपत्वा विशेषात् विज्ञेयत्वा विशेषाच्च न युक्तं विज्ञातृत्वम् यदि हि देहादि संघातः रूपाद्यात्मकः सन्
रूपादीन् विजानीयात् बाह्याः अपि रूपादयः अन्योन्यं स्वं स्वं रूपं च विजानीयुः न च एतदस्ति देहादि संघातस्य अपि अर्थात देहादि संघात विषय यदा भवता उच्यते सर्वः लोकः स्वात्मानं देहादि संघात युक्तमेव विजानाति तस्मात् पृथक् इति अहं नाहं देहः नाहं मनः नाहं बुद्धिः नाहम् इन्द्रियाणि इति तु सर्वः लोकः न विजानाति न व्यवहरति इति एतदुच्यते एतस्मिन् देहादि संघाते अपि देहादि संघातस्य अपि शब्दादि स्वरूपत्वा विशेषात् शब्दादि स्वरूपत्वा विशेषात् अर्थात अविशेषः यथा शब्दः रूपः रसः गन्धः इत्यादि शब्दादि ये स्वरूपाः सन्ति विज्ञेयत्वा विशेषाच्च विज्ञेयत्वस्य अपि अविशेषः न युक्तम विज्ञातृत्वम् अर्थात शब्दादिकम अधिकृत्य रूपादिकम अधिकृत्य रसादिकम अधिकृत्य विज्ञातृत्वं यच्चिन्तयति देहादिकम अर्थात देहादिकम विजानाति इति विषयः अस्ति देहादिकम अधिकृत्य एव सः अतः अत्र विचारं कारयति शब्दादिकं जानाति खलु रसादिकं जानाति खलु अतः शब्दज्ञानं रसज्ञानम् एवं पश्यामः चेत् शब्दादि स्वरूपस्य इत्युक्ते शब्दस्वरूपं यदस्ति रसस्वरूपं यदस्ति एतेषां सर्वेषाम् अथवा रूपं यत्किमपि अस्ति तत्सर्वं दृश्यमेव एतस्मिन् कापि भिन्ना भिन्नः भेदः इत्युक्ते नास्ति तत्सर्वं दृश्यमेव शब्दादि स्वरूपत्व अविशेषात् पुनः ज्ञेयत्वस्य च अविशेषात् ज्ञेयत्वमपि तस्मिन्नपि भेदः नास्ति अतः एतत् अविशेषत्वं स्वीकृत्य विज्ञातृत्वम् इति कथनं न योग्यम् अर्थात एवं व्याख्यां कर्तुं न शक्नोति देहादि विलक्षणम् अहमिति यदुच्यते यदा सः देहादिकम् अधिकृत्य अपि विचारयति तदानीमपि सः देहादि तु नास्ति एव अयम् आत्मा देहादिकम् अधिकृत्य यदा शब्दादि विषयान् जानाति तदानीमपि आत्मा देहादि तु नास्ति एव अतः तेषु सर्वेषु विषयेषु ये केऽपि विषयाः सन्ति ते एते सर्वेऽपि विषयाः शब्दादि विषयाः बाह्याः एव शब्दः इत्युक्ते यदा देहादि आत्मानम् अधिकृत्य अहं ज्ञाता इति चिन्तयामि तर्हि देहादिषु किं किमस्ति इन्द्रियं श्रोत्रेन्द्रियं चक्षुरेन्द्रियं चक्षुरेन्द्रियं श्रोत्रेन्द्रियं जानाति वा चक्षुरेन्द्रियं श्रोत्रेन्द्रियं रसनेन्द्रियं चक्षुरेन्द्रियं अपि चक्षुरेन्द्रियं न जानाति इन्द्रियं स्वात्मानम् अपि अवबोद्धुं न शक्नोति अत्र किं वक्तुमिच्छति इति अर्थः ज्ञातव्यः इत्युक्ते
एतानि यानि इन्द्रियाणि सन्ति तानि सर्वाणि इन्द्रियाणि अपि परस्परम् एकैकम् अवबोद्धुं न शक्नुवन्ति। तेषु अवबोधन सामर्थ्यं नास्ति। इन्द्रियं स्वात्मानम् अपि यदा अवबोद्धुं न शक्नोति तदा अन्यान् अवबोद्धुं सामर्थ्यं कथं भवेत् इति प्रायः। अतः इति अस्ति अविशेषता इत्युक्ते समानता। अविशेषता इत्युक्ते समानता। तेषु सर्वेषु एषा समानता अस्ति। एवं चेत् यदा देहादि संघाताः एते ये सन्ति ते एते परस्परं यदा स्वात्मानं स्वस्य स्वस्य रूपम् अवगन्तुं न शक्नुवन्ति एवं चेत् एतेषाम् एतद् यत् विज्ञातृत्वं यदुच्यते तत् अर्थात् अहं देहादि संघातयुक्तः सर्वान् विषयान् जानामि इति विज्ञातृत्वं कथम् इति वक्तुं शक्यते इत्युक्ते इति कथनं न युक्तम् इति अभिप्रायः। यदि हि देहादि संघातः रूपाद्यात्मकः सन् देहादि संघातः इत्युक्ते देह इन्द्रियाणि एतत् कीदृशमस्ति किं स्वरूपमस्ति रूपादि ज्ञानयुक्तम् अतः रूपादि सर्वविषयादि तद्युक्तमस्ति अतः रूपाद्यात्मकः तत्तत् रूप इति। एवं एवं सन् अपि रूपादीन् विजानीयात्। यदि रूपादीन् इत्युक्ते यथा रूपं शब्दः इति रूप एवं रूपः शब्दं विजानीयात् शब्दः रूपं विजानीयात् स्पर्शः एवमेव स्पर्शः गन्धः इत्यादि विषयाः एते सर्वे परस्परं विजानीयुः। यदि एतेषु विज्ञातृत्वम् अस्ति तर्हि परन्तु एवं नास्ति अनुभवेन एवं नास्ति। अतः एतेषु विज्ञातृत्वम् इति कथं वक्तुं शक्यते इत्युक्ते एवं चेतपि यदि यः कश्चन यथा अयं सर्वो लोकः देहादि लक्षणमधिकृत्य देहादिकमधिकृत्य एव स्वात्मनः विज्ञातृत्वम् यदि विचारयति तर्हि अयं विचारः अयं बोधः तस्य मिथ्या अस्ति। सः न जानाति इत्यर्थः। अतः अज्ञानेन एवं तस्य व्यवहारः अस्ति। अन्यथा एतानि इन्द्रियाणि इत्युक्ते देहः अपि वस्तुतः जडमेव इन्द्रियाणि अपि जडमेव जड जडत्वेन कथं बोधः। अतः सर्व जड़ पदार्थानाम् अयमेव विषयः अस्ति तत्र एषा एव अविशेषता अस्ति इत्युक्ते सामान्यं लक्षणम् अस्ति। अन्यथा किं भवेत् अन्यथा पाषाणः अपि शब्दं कुर्यात् पाषाणेषु अपि युद्धं भवेत् लौहेषु सुवर्णेषु अपि परस्परं युद्धं भवेत् कलहः भवेत् तेषु सर्वेषु अयं बोधः आगच्छेत् खलु। मरणानन्तरमपि देहः उत्थाय गच्छेत् मृत्युः कथं भवेत्। अतः एवं तु नास्ति इति विचारः अत्र अपेक्षते। अतः अत्र किमुच्यते यदि हि देहादि संघातः रूपाद्यात्मकः
अर्थात रूपाद्यात्मकः अयं देहादिसङ्घातः यदि रूपादीन विषयान् यदि विजानीयात्, बाह्याः एते सर्वे रूपादयः, यदि एवं चेत् अन्योन्यं स्वं स्वं रूपं च विजानीयुः। न चेतदस्ति, परन्तु एवं नास्ति। स्पष्टमेतत्। देहादि इन्द्रियादिषु यदि विज्ञातृत्वम् इति कल्पयति, सामान्यः अर्थः, यथा अहं विज्ञाता इत्युक्ते अहं रूपादि विषयान् सर्वान् अहमेव जानामि, यथा अहं विज्ञाता। अत्र विज्ञातृत्वं कुत्र अस्ति? इन्द्रियेषु विज्ञातृत्वम् अस्ति इति चिन्तयति चेत् तदा पंच इंद्रियाणि सन्ति, ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि। अतः तानि सर्वाणि पंच ज्ञानेन्द्रियाण्यपि विज्ञातारः स्युः, विज्ञातृत्वं तत्र। अतः एकैकः अपि विज्ञाता अपरं विजानीयात्। देहाधिकम् अधिकृत्य अहं भवन्तं जानामि इति, तदा देहाधिकम् अधिकृत्य भवान् मां जानाति इति। परन्तु एवं चेत् मूर्छावस्थायामपि देहः किमर्थं सर्वान् न जानाति? मृत्यु अनन्तरं देहः एते सर्वे माम् अत्र श्मशानं प्रति आनीतवन्तः, इदानीं किञ्चित् सर्वेषां कृते धन्यवादं ददामि इति किमर्थं न ददाति? दातव्यम्। अतः अत्र किम् अवबोद्धव्यं भवति? एतद् यत् व्यावहारिके जगति यदि एवम् उच्यते तर्हि तस्य तात्पर्यमस्ति स्वात्मनः प्रति, आत्मनः स्वरूपं प्रति तस्य अज्ञानम् एव इत्यर्थः। अतः अज्ञानेनैव व्यवहृतिः। एतदर्थमत्र देहादि इन्द्रियाणि तेषु विज्ञातृत्वमिति नास्ति। यदि विज्ञातृत्वं भवति तर्हि तानि इन्द्रियाणि देहादि संघातः अस्ति, तेषु इन्द्रियादिकं सर्वमपि एते परस्परं विजानीयुः, परन्तु ते न जानन्ति इति। तस्मात् देहादि लक्षणांश्च रूपादीन् एतेनैव देहादि व्यतिरिक्तेनैव विज्ञान स्वभावेन आत्मना विजानाति लोकः इति स्पष्टम्। एतेन विचारेण किं फलितं? देहादि लक्षणांश्च, अर्थात देहादयः तेषां लक्षणानि एतत् सर्वं रूपादीन् एतेन एव देहादि व्यतिरिक्तेन एव विज्ञान स्वभावेन आत्मना, अर्थात अयम आत्मा यह विज्ञान स्वभावः अस्ति, अयम विज्ञान स्वभावः आत्मा स्वात् देहादि व्यतिरिक्तेन एव, अर्थात अहम नाहम देहः इति वदति चेत् अहम देहः नास्मि इत्युक्ते देहः मत्तः पृथक्। नाहम इंद्रियाणि इति वदति, अतः इंद्रियाणि मत्तः पृथक् इति न वदति चेत् पृथक् नास्ति वा? नाहम देहः इति कोऽपि न वदति चेत् सः देहात् पृथक् नास्ति वा? अस्ति, न जानाति। अहम् अंधः इति वदति चेत् तस्य इन्द्रियम् अधिकृत्य अंधः इति वदति, परन्तु यदा सः स्वात्मानं सम्यक्तया जानाति, अंधत्वं यदस्ति अंधत्वम् अंधता इति तत् इंद्रिय विषयः अस्ति, न तु मम इति जानाति चेत् अंधः अपि नाहम् अंधः इति जानाति। परन्तु अहम् अंधः इति यदा वदति तदानीमपि आत्मनि अंधः इति आरोपणमेव अस्ति।
आत्मस्वरूपेण तो सः अंधः नास्ति एव। अतः जानाति न जानाति इति विवेक विषयः अस्ति, विज्ञान विषयः अस्ति। एवं चेत जड़ पदार्थेषु विज्ञातृत्वं न कदापि संभवति इति स्पष्टतया बोद्धव्यम्। इंद्रियाणि अपि जड़ानि एव सन्ति, देहः अपि जड़ः एव अस्ति। अतः एतेन किं स्पष्टं भवति? देहादि लक्षणांश्च रूपादीन्, अर्थात रूपादि विषयाः देहादीनां किमपि लक्षणं स्वरूपं तत्सर्वमपि देहादि व्यतिरिक्तेन एव, अर्थात अयमात्मा एतान् सर्वान् देह धर्मान् जानाति। अतः यत् जानाति तत् मत्तः पृथक् इत्युक्ते तद् दृश्यम्। देहः मम कृते दृश्यम्, देह धर्माः मम कृते दृश्याः, इन्द्रियाणि मम कृते दृश्यानि, इन्द्रिय धर्माः तेऽपि दृश्याः। एवं मनः मम कृते दृश्यम्, मनसः धर्माः अपि दृश्याः। बुद्धिः मम कृते दृश्यकोटौ एव, अतः बुद्धेः विषयाः अपि धर्माः। अतः अहं नाहम् इन्द्रियाणि, नाहं मनः, नाहं बुद्धिः, देह धर्मादयः एते सर्वे, इन्द्रियादि धर्मादयः एते सर्वे मत्तः पृथक् सन्ति, मम विषयाः सन्ति, अहं तेषां ज्ञाता अस्मि इति। अतः प्रत्येकमपि अहं जानामि, तस्मात् मया मम विज्ञान स्वभावेन आत्मना इति सर्वः अपि लोकः विजानाति, सर्वोऽपि जानाति इत्यर्थः। शिष्टम् अनन्तरं पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः स्वामी। ॐ धन्यवादः। ॐ अच्छा। ॐ धन्यवादः स्वामी। धन्यवादः स्वामीजी। नारायण। धन्यवादः स्वामीजी, शुभदिनम्। ॐ ॐ प्रणमामि स्वामी। ॐ ॐ ॐ। अत्र किञ्चित् विचारस्य विषयः अस्ति, किञ्चित् विचारं कुर्वन्तु। इतोपि अस्पष्टं चेत् वयम् अग्रिमसत्रे विचारयामः। किमस्ति, ये अनात्मानः विषयाः सन्ति, तान् सर्वान् विषयान् अधिकृत्य सर्वेषां व्यवहारः भवति। ममापि व्यवहारः, भवतामपि व्यवहारः भवति। अतः तत् आलोडयितुमेव अत्र एतस्मिन् प्रकरणे अयं विषयः अस्ति। अतः यदा विज्ञाता इति विज्ञातृत्वम् अहं जानामि इति यदा वदति, तदा देहेन्द्रियादिकम् अधिकृत्य एव सः वदति अहं जानामि इति। तत्र एव अस्माकं विचारः करणीयः भवति। देहादीनां विज्ञातृत्वं तु नास्ति एव। देहादिकम् अधिकृत्य अहं तिष्ठामि इत्युक्ते तादात्म्यं तथा अस्ति। एतस्मात् कारणात् अहम् एवं व्यवहारं करोमि, परन्तु व्यवहारदृष्ट्यापि देहादयः किमपि जानीयुः इति न सम्भवति। एवं किञ्चिदपि विचारं कुर्मः चेत् स्पष्टतया अवबुध्यते। अतः एषः विचारः स्पष्टः चेत् निरन्तरम् अस्माकमपि स्वरूपस्य बोधः तिष्ठति। अयम् अभिप्रायः। तदर्थमत्र विषयस्य आलोडनं प्रचलति इत्यर्थः। किञ्चित् विचारः करणीयः।
निश्चय, धन्यवादः। नमो नमः स्वामिने। नमो नमः। शुभदिनम्। ओम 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 ओम। अस्तु। अस्तु, मिलामः। ओम ओम।